श्री त्रैलोक्य मंगल कवचम श्री नारद उवाच भगवन सर्वधर्मज्ञ कवचम यत् प्रकाशितम त्रैलोक्य मंगलम नाम कृपया कथय प्रभो। सनत कुमार उवाच शृणु वक्षामि विप्रेन्द्र कवचम परमाद्भुतम नारायणेन कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं मह्यं परं स्नेहाद्वदामि ते अतिगुह्यतरं तत्त्वं ब्रह्ममन्त्रौघविग्रहं यद्धृत्वा पठनाद्ब्रह्मा सृष्टिं वितनुते ध्रुवं यद्धृत्वा पठनात्पाति महालक्ष्मीर्जगत्त्रयम् पठनाद्धारणाच्छम्भुः संहर्ता सर्वमन्त्रवित् त्रैलोक्यजननी दुर्गा महिषादिमहासुरान् वरतृप्ताञ्जघानैव पठनाद्धारणाद्यतः एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः इदं कवचमत्यन्त गुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमवाप्नुयात् त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिश्चन्दश्च गायत्री देवो नारायणस्वयम् धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु नमो नारायणाय च फालं मे नेत्रयुगुलम् अष्टार्णो भुक्तिमुक्तिदः क्लीं पायाच्छ्रोत्रयुग्मं चै एकाक्षरः सर्वमोहनः क्लीं कृष्णाय सदा घ्राणम् गोविन्दायेति जिह्विकां गोपीजनपदवल्लभाय स्वाहाननं मम अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनपदवल्लभाय स्वाहा भुजद्वयं क्लीं ग्लौं क्लीं श्यामलाङ्गाय नमस्कन्धौ रक्षाक्षरः क्लीं कृष्णः क्लीं करौ पायात् क्लीं कृष्णायाङ्गतोऽवतु हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनौ मम गोपालायाग्निजायातं कुक्षियुग्मं सदावतु क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमम् कृष्णगोविन्दकौ पातु स्मरद्यौजेयुतौ मनुः अष्टाक्षरः पातु नाभिं कृष्णेति द्व्यक्षरोऽवतु पृष्ठं क्लीं कृष्णकं गल्लः क्लीं कृष्णाय द्विरान्तकः सक्तिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम् ऊरुसप्ताक्षरं पायात् त्रयोदशाक्षरोऽवतु श्रीं ह्रीं क्लीं पदतो गोपी जनवल्लभपदं ततः श्रिया स्वाहेति पायु वै क्लीं ह्रीं श्रीं सदशार्णकः जानुनी च सदा पातु क्लीं ह्रीं श्रीं च दशाक्षरः त्रयोदशाक्षरः पातु जङ्घे चक्रद्युदायुधः अष्टादशाक्षरो ह्रीं श्रीं पूर्वको विंशदर्णकः सर्वाङ्गं मे सदा पातु द्वारकानायको बली नमो भगवते पश्चाद् वासुदेवाय तत्परम् ताराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु श्रीं ह्रीं क्लीं च दशार्णस्तु
क्लीं ह्रीं श्रीं षोडशार्णकः गदाद्युधाय युधो विष्णुर् मामग्नेर्दिशि रक्षतु। ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु। तारो नमो भगवते रुक्मिणी वल्लभाय च स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु। क्लीं ऋषिकेशवंशाय नमो मां वारुणोऽवतु। अष्टादशार्णः कामान्तो वायव्ये मां सदावतु। श्रीं मायाकामतृष्णाय गोविन्दाय द्विको मनुः। द्वादशार्णात्मको विष्णुर् उत्तरे मां सदावतु। वाग्भवं कामकृष्णाय ह्रीं गोविन्दाय तत्परम्। श्रीं गोपीजनवल्लभाय स्वाहाहस्तौ ततः परम्। द्वाविंशत्यक्षरो मन्त्रो मामैशान्ये सदावतु। कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं। नमामि देवकीपुत्रं नृत्यराजानमच्युतं। द्वात्रिंशदक्षरो मन्त्रो प्यधो मां सर्वदावतु। कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नोऽन्नङ्गः प्रचोदयाद् एषां मां पातु चोर्ध्वतः। इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहं त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं। ब्रह्मणा कथितं पूर्वं नारायणमुखाच्रुतं तव स्नेहान्मया ख्यातं प्रवक्तव्यं न कस्यचित्। गुरुं प्रणम्य विधिवत् कवचं प्रपठेत् ततः। सत्कृद्विस्त्रिर्यथा ज्ञानं स हि सर्वतपोमयः। मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः। शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः। हवनादीन् दशांशेन कृत्वा तत्साधये ध्रुवं। यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं। मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्या विधानतः। स्पर्धामूर्धूर्य सततं लक्ष्मीर्वाणी वसेत्ततः। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सत्कृत्। दशवर्षसहस्राणि पूजायाः फलमाप्नुयात्। भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि। कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः। अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि यान्येव प्रादक्षिण्यं भुवस्तथा। कलां नाहर्ति तान्येव सकृदुच्चारणात्ततः। कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः। त्रैलोक्यं क्षोभयत्येव त्रैलोक्यविजयी स हि। इदं कवचमज्ञात्वा यजेद्यः पुरुषोत्तमं। शतलक्षप्रजप्तोऽपि न मन्त्रस्तस्य सिद्धति। इति श्रीनारदपाञ्चरात्रे ज्ञानामृतसारे त्रैलोक्यमङ्गलकवचम्।